गंगालहरी। समृद्धं सौभाग्यं सकलवसुधायाः किमपि तन् महेश्वर्यं लीलाजनितजगतः खण्डपरशोः श्रुतीनां सर्वस्वं सुकृतमथमूर्तं सुमनसां सुधासोदर्यन्ते सलिलमशिवं नः शमयतु दरिद्राणां दैन्यं दुरितमथ दुर्वासनहृदां द्रुतं दूरीकुर्वन् सकृदपि गतो दृष्टिसरणिम् अपिद्रागाविद्याद्रुमदलनदीक्षा गुरुरिह प्रवाहस्ते वारां श्रियमयमपारां दिशतु नः उदञ्चन्मार्तण्डस्फुटकपटहेरम्बजननी कटाक्षव्याक्षेपक्षणजनितसंक्षोभनिवहाः भवन्तु त्वङ्गन्तो हरशिरसि गङ्गातनूभुवः तरङ्गाः प्रोत्तुङ्गा दुरितभयभङ्गाय भवताम् तवालं वादम्बस्फुरदलघुगर्वेण सहसा मया सर्वे वज्ञासरणिमथनीताः सुरगणाः इदानीमौदास्यं भजसि यदि भागीरथि तदा निराधारो हारोदिमि कथय केशामिह पुरः स्मृतिं याता पुंसामकृतसुकृतानामपि च या हरत्यन्तस्तन्द्रां तिमिरमिव चन्द्रांशुसरणिः इयं सा ने मूर्तिः सकलसुरसंसेव्यसलिला इयं सा ते मूर्तिः सकलसुरसंसेव्यसलिला ममान्तस्सन्तापं त्रिविधमपि पापं च हरताम् अपि प्राज्यं राज्यं त्रिडमिव परित्यज्य सहसा विलोलद्वानीरन्तव जननि तीरं श्रितवताम् सुधातस्वादीयः सलिलभरमातृप्तिपिबतां जनानामानन्दः परिहसति निर्वाणपदवीम् प्रभाते स्नातीनां नृपतिरमणीनां कुचतटी गतो यावन्मातर्मिलति तव तोयैर्मृगमदः मृगास्तावद्वैमानिकशतसहस्रैः परिवृता विशन्ति स्वच्छन्दं विमलवपुषो नन्दनवनम् स्मृतं सद्यः स्वान्तं विरचयति शान्तं सकृदपि प्रगीतं यत्पापं झटिति भवता पञ्चहरति इदं तद्भङ्गेति श्रवणरमणीयं खलु पदं मम प्राणप्रान्ते वदनकमलान्तर्विलसतु यदन्तः खेलन्तो बहुलतरसन्तोषभरिता नकाकानाकाधीश्वरनगरसाकाङ्क्षमनसः निवासाल्लोकानां जनजनिमरणशोकापहरणं तदेतत्ते तीरं श्रमशमनधीरं भवतु नः न यत्साक्षाद्वेदैरपि गलितभेदैरवसितं न यस्मिन् जीवानां प्रसरति मनोवागवसरः निराकारं नित्यं निजमहिमनिर्वासिततमो विशुद्धं यत्तत्त्वं सुरतटिनितत्त्वन्न विषयः महादानैर्ध्यानैर्बहुविधविधानैरपि च यन् न लभ्यं घोराभिः सुविमलतपोराशिभिरपि अचिन्त्यं तद्विष्णोः पदमखिलसाधारणतया ददानाकेनासित्वमिह तुलनीया कथय नः नृणामीक्षामात्रादपि परिहरन्त्या भवभयं शिवायास्ते मूर्तेः क इह महिमानं निगदतु अमर्षम्लानायाः परममनुरोधं गिरिभुवो विहाय श्रीकण्ठशिरसि नियतं धारयति यां विनिन्द्यान्युन्मत्तैरपि च परिहार्याणि पतितैरवाच्यानि
पतितैरवाच्यानि व्रात्यैः सपुलकमपास्यानि पिशुनैः हरन्ति लोकानामनवरतमेनांशिकीयताम् कदाप्यश्रान्ता त्वं जगति पुनरेका विजयसे स्खलन्ति स्वर्लोकादवनितलशोकापहृतये जटाजूटग्रन्थौ यदसि विनिबद्धा पुरभिदा अये निर्लोभानामपि मनसि लोभं जनयतां गुणानामेवायं तव जननि दोषः परिणतः जडानन्धान् पङ्गून् प्रकृतिबधिरानुक्तिविकलान् ग्रहग्रस्तानस्ताखिलदुरितनिस्तारसरणीन् निलिम्पैर्निर्मुक्तानपि च निरयान्तर्निपततो नरानम्बत्रातुं त्वमिह परमं भेषजमसि स्वभावस्वच्छानां सहजशिशिराणामयमपारस्ते मातर्जयति महिमा कोऽपि जगति मुदायं गायन्ति द्युतलमनवद्यद्युतिभृतः समासाद्याद्यापि स्फुटपुलकसान्द्राः सगरजाः कृतक्षुद्रैनस्कानथ झटिति सन्तप्तमनसः समुद्धर्तुं सन्ति त्रिभुवनतले तीर्थनिवहाः अपि प्रायश्चित्तप्रसरणपथातीतचरितान्नरानूरीकर्तुं त्वमिव जननि त्वं विजयसे निधानं धर्माणां किमपि च विधानं नवमुदां प्रधानं तीर्थानाममलपरिधानं ते जगतः समाधानं बुद्धिरथ खलु तिरोधानमधियां श्रियामाधानं नः परिहरतु तापं तव वपुः पुरोधावं धावं द्रविणमदिराघूर्णितदृशां महीपानां नानातरुणतरखेदस्य नियतं ममैवायं मन्तुः स्वहितशतहन्तुर्जडधियो वियोगस्ते मातर्यदि हि करुणातः क्षणमपि मरुल्लीलालोलहरिलुलिताम्भोजपटलीस्खलत्पांशुव्रातच्छुरण विसरत्कौङ्कुमरुचि सुरस्त्रीवक्षोजक्षरदगरुजं बालजटिलं जलन्तेजं बालं मम जननजालं जरयतु समुत्पत्तिः पद्मा रमणपदपद्मामलनखान्निवासः कन्दर्पप्रतिभटजटाजूटभवने अथायं व्यासङ्गो हतपतितनिस्तारणविधौ न कस्मादुत्कर्षस्तव जननि जागर्तु जगति न गेभ्यो यान्तीनां कथय तटिनीनां कथमया पुराणां संहर्तुस्सुरधुनिकपर्दोधिरुरुहे कया वा श्रीभर्तुः पदकमलमक्षालिसलिलैः तुलालेशो यस्यां तव जननि दीयेत कविभिः विधत्तां निःशङ्कं निरवधि समाधिं विधिरहो सुखं शेषे शेतां हरिरविरतं नृत्यतु हरः कृतं प्रायश्चित्तैरलमथ तपोदानयजनैः सवित्रीकामानां यदि जगति जागर्ति जननी अनाथस्नेहार्द्रां विगलितगतिः पुण्यगतिदां पतन् विश्वोद्धर्त्रीं गदविगलितसिद्धविषयं सुधासिन्धुं तृष्णाकुलितहृदयो मातर्मयं शिशुः सम्प्राप्तस्त्वामहमिह विदध्यासमुचितं
विलीनो वैवस्वतनगरकोलाहलभरो गता दूता दूरं क्वचिदपि परेतान् मृगयितुम् विमानानां व्रातो वितलयति वीथिर्दिविशदां कथा ते कल्याणी यदवधिमहि मण्डलमगात् स्फुरत्कामक्रोधप्रबलतरसञ्जातजटिलज्वरज्वालाजालज्वलितवपुषां नः प्रतिदिनम् हरन्तां सन्तापं कमपि मरुदुल्लासलहरिच्छटा चञ्चत्पाथः कणशरणयो दिव्यसरितः इदं हि ब्रह्माण्डं सकलभुवनाभोगभवनं तरङ्गैर्यस्यान्तर्लुठति परितस्तिन्दुकमिव स एष श्रीकण्ठप्रवितजटाजूटजटिलो स एष श्रीकण्ठप्रवितजटाजूटजटिलो जलानां सङ्घातस्तव जननि तापं हरतु नः तृपन्ति तीर्थानि त्वरितमिह यस्योद्धृतिविधौ करं कर्णे कुर्वन्त्यपि किल कपालिप्रभृतयः इमं त्वं मामम्ब त्वमियमनुकम्पार्द्रहृदये पुनाना सर्वेषामघमथनदर्पन्दलयसि स्वपाकानां व्रातैरमितविचिकित्सा विचलितैः विमुक्तानामेकं किल सदनमेनः परिषदाम् अहो मामुद्धर्तुं जननि घटयन्त्याः परिकरं तव श्लाघां कर्तुं कथमिमसमर्थो नरपशुः न कोऽप्येतावन्तं खलु समयमारभ्य मिलितो यदुद्धारादाराद्भवति जगतो विस्मयभरः इति मामीहान्ते मनसि चिरकालं स्थितवतीमयं सम्प्राप्तोऽहं सफलयितुमम्ब प्रणयनः स्ववृत्तिव्यासङ्गो नियतमथमिथ्याप्रलपनं कुतर्केष्वभ्यासः सततपरपैशून्यमननम् अपि श्रावं मम तु पुनरेवं गुणगणान्विते त्वत्को नाम क्षणमपि निरीक्षेत वदनं विशालाभ्यामाभ्यां किमिहि नयनाभ्यां खलु फलं नयाभ्यामालीढा परमरमणीया तव तनुः अयं हिन्यक्कारो जननि मनुजस्य श्रमणयोः ययोर्नान्तर्यातस्तव लहरिलीलाकलकलः विमानैः स्वच्छन्दं सुरपुरमयन्ते सुकृतिनः पतन्ति द्राक्पापा जननि नरकान्तः परवशाः विभागोऽयं तस्मिन्नशुभमयमूर्तौ जनपदे न यत्र त्वं लीलादलितमनुजा शेषकलुषा अपि घ्नन्तो विप्रा न विरतमुसन्तो गुरुसतीः पिबन्तो मयिरेयं पुनरपि हरन्तश्च कनकम् विहाय त्वय्यन्ते तनुमतनुदानाध्वरजुषामुपर्यं वक्रीडन्त्यखिलसुरसम्भावितपदाः अलभ्यं सौरभ्यं हरति सततं यस्सु मनसां क्षणादेव प्राणानपि विरहशस्त्रक्षतहृदाम् त्वदीयानां लीलाचलितलहरीणां व्यतिकरात् पुनीते सोऽपित्रागहः पममानस्त्रिभुवनं कियन्तः सन्ते के नियतमिह लोकार्थघटकाः परिपूतात्मानः कति च परलोकप्रणयिनः
सुखं शेते मातस्तव खलु कृपातः पुनरयं जगन्नाथ सस्वत्वजिनिहितलोकद्वयभरः भवत्या हि व्रात्या धमपतितपाखण्डपरिषत् परित्राणस्नेहश्लथयितुमशक्यः खलु यथा ममाप्येवं प्रेमा दुरितनिवहेष्वम्बजगति स्वभावोऽयं सर्वैरपि खलु यतो दुष्परिहरः प्रदोषान्तर्नृत्यत्पुरमथनलीलोद्धृतजटा भोगप्रेङ्खल्लहरिभुजसन्तानविधुतिः बिलक्रोढक्रीडज्जलडमरुटङ्कारसुभगस्तिरोधत्तां तापं त्रिदशतटिनी ताण्डवविधिः सदैव त्वय्येवार्पितकुशलचिन्ताभरमिमं यदि त्वं मामम्बत्यजसि समयेऽस्मिन् सुविषमे तदा विश्वासोऽयं त्रिभुवनतलादस्तमयते निराधारा चेयं भवति खलु निर्व्याजकरुणा कपर्दादुल्लस्य प्रणयमिलदर्धाङ्गयुवतेः पुरारेः प्रेङ्खन्त्यो मृदुलतरसीमन्तसरणौ भवान्यासापत्यस्फुरितनयनं कोमलरुचा करेणाक्षिप्तास्ते जननि विजयन्तां लहरयः प्रपद्यन्ते लोकाः कति न भवतीमत्र भवति मुपाधिस्तत्रायं स्फुरति यदभीष्टं वितरसि शपेतुभ्यं मातर्मम तु पुनरात्मा सुरधुनिस्वभावादेव त्वय्यमितमनुरागं विधृतवान् ललाटे यालोकैरिह खलु सलीलं तिलकिता तमोहन्तुं धत्ते तरुणतरमार्तण्डतुलनाम् विलुम्पन्ति सद्यो विधिलिखितदुर्वर्णसरणिं त्वदीया सा मृत्स्ना मम हरतु कृत्स्नामपि शुचं नरान्मूढास्तत्तज्जनपदसमासक्तमनसो हसन्तः सोल्लासं विकचकुसुमव्रातमिषतः पुराणासौरभ्भिः सततमलिनो नित्यमलिनान् सखायो नः सन्तु त्रिदशतटिनीतीरतरवः यजन्ते के देवान् कठिनतरसेवांस्तदपरे वितानव्यासक्ता यमनियमरक्ताः कतिपये अहन्तु त्वन्नामस्मरणकृतकामस्त्रिपथगे जगज्जालं जाने जननि तृणजालेन सदृशम् अविश्रान्तं जन्मावधिषु कृतजन्मार्जनकृता सतां श्रेयः कर्तुं कति न कृतिनः सन्ति विबुधाः निरस्तालम्बानां कृतसुकृतानां तु भवति विनामुष्मिल्लोके न परमवलोके हितकरम् तयः पीत्वा मातस्तव सपदि यातः सहचरैः विमूढैः सम्भ्रन्तुं क्वचिदपि न विश्रान्तिमगमम् इदानीमुत्सङ्गे मृदुपवनसञ्चारशिशिरे चिरादुन्निद्रं मां सदय हृदये शायय चिरम् वधानद्रागे वद्रढिमरमणीयं परिकरं किरीटे बालेन्दुं नियमय पुनः पन्नगगणैः न कुर्यास्त्वं हेलामितरजनसाधारणतया जगन्नाथस्यायं सुरधुनिसमुद्धारसमयः शरच्चन्द्रश्वेतां शशिसकलश्वेतालमुकुटां करैः कुम्भाम्भोजे वरभयनिरासौ च दधतीं
सुधाधाराकाराभरणवसनां शुभ्रमकरस्थितां त्वां ये ध्यायन्त्युदयति न तेषां परिभवः दरस्मितसमुल्लसद्वदनकान्तिपूरामृतैः भवज्ज्वलनभरदितान्ननिशमूर्जयन्ति नरान् चिरेकमयचन्द्रिकाच्ययचमत्कृतिं तन्वती तनोतु मम सन्तनोः सपदि सन्तनोरङ्गना मन्त्रैर्मीलितमौषधैर्मुकुलितं त्रस्तं सुराणाङ्गणैः स्रस्तं सान्द्रसुधारसैर्विदलितं गारुत्मतैर्ग्रावभिः विचिक्षालितकालियाहितपदे स्वर्लोककल्लोलिनि त्वं तापं तिरयाधुना मम भवज्ज्वालाबलीढात्मनः द्यूते नागेन्द्रकृत्रिप्रमथगणमणिश्रेणिनन्दीन्दुमुख्यं सर्वस्वं हारयित्वा स्वमथ पुरभिरिद्राक्पणीकर्तुकामे साकूतं हैमवत्या मृदुलहसितया वीक्षितायास्तवां भव्यालोलोल्लासि वल्गल्लहरि नटघटिताण्डवं नः पुनातु विभूषितानङ्गरिपूत्तमाङ्गा सद्यः कृतानेकजनार्तिभङ्गा मनोहरोत्तुङ्गचलत्तरङ्गा गङ्गा ममाङ्गान्यमलीकरोतु इमां पीयूषलहरीं जगन्नाथेन निर्मितां यः पठेत् तस्य सर्वत्र जायन्ते सुखसम्पदः।